श्रीसूर्यदेवदयिते तव सुप्रभातम्। चित्ते करोमि सवितारमनन्तमाद्यम् रक्ताम्बराभरणभूषितमत्तमूर्तिम् सम्फुल्लपद्मविलसत्करपद्मजं त्वाम् श्रीसूर्यदेवदयिते तव सुप्रभातम्। सप्ताश्ववल्लभविशिष्टतनुं सदाहम् प्रफुल्लाब्जहस्तं प्ररोचं तमर्कम् त्रयीवेदमात्यन्तशून्यं दिनेशम् श्रीसूर्यदेवरदयिते तव सुप्रभातम्। महेन्द्र प्रतिष्ठा क्रियासु प्रसन्नम् तमादित्यमारोग्यदातारमीडे जगज्जन्म हेतु।